स्वागत है किस्से और कहानियों में टेल्स फ्रॉम the heart. आज हम शिव जी के सहस्त्रनामावली का उच्चारण करेंगे और जो आपको ये वर्णन पसंद आता है तो please like share and subscribe करें और कमेंट बॉक्स में हर हर महादेव लिखिए और आने वाली वीडियो को देखने के लिए प्लीज़ प्रेस बेल आइकन। चलिए शुरू करते हैं। ओम स्थिराय नमः, ओम स्थाणवे नमः, ओम प्रभवे नमः, ओम भीमाय नमः, ओम प्रवराय नमः, ओम वरदाय नमः, ओम वराय नमः, ओम सर्वात्मने नमः, ओम सर्वविख्याताय नमः, ओम सर्वस्मै नमः, ओम सर्वकराय नमः, ओम भवाय नमः, ओम जटिने नमः, ओम चर्मिणे नमः, ओम शिखंडिने नमः, ओम सर्वाज्ञे नमः, ओम सर्वभावनाय नमः, ओम हराय नमः, ओम हरिणाक्षाय नमः, ओम सर्वभूतहराय नमः, ओम प्रभवे नमः, ओम प्रवर्ते नमः, ओम निवृत्ते नमः, ओम नियताय नमः, ओम शाश्वताय नमः, ओम ध्रुवाय नमः, ओम शमशानवासिने नमः, ओम भगवते नमः, ओम खचराय नमः, ओम गोचराय नमः, ओम अर्दनाय नमः, ओम अभिवाद्याय नमः, ओम महाकर्मणे नमः, ओम तपस्विने नमः, ओम भूत भावनाय नमः, ओम उन्मत्तवेश प्रच्छन्नाय नमः, ओम सर्वलोक प्रजापते नमः, ओम महारूपाय नमः, ओम महाकायाय नमः, ओम वृषरूपाय नमः, ओम महायशेष नमः, ओम महात्मने नमः, ओम सर्वभूतात्मने नमः, ओम विश्वरूपाय नमः, ओम महाहन्वे नमः, ओम लोकपालाय नमः, ओम अंतहितात्मने नमः, ओम प्रसादाय नमः, ओम हय गर्दभे नमः, ओम पवित्राय नमः, ओम महत्ते नमः, ओम नेमाय नमः, ओम नियमाश्रिताय नमः, ओम सर्वकर्मणे नमः, ओम स्वयंभूताय नमः, ओम आदये नमः, ओम आदिकराय नमः, ओम निधये नमः, ओम सहस्राक्षाय नमः, ओम विशालाक्षाय नमः, ओम सोमाय नमः, ओम नक्षत्र साधकाय नमः, ओम चंद्राय नमः, ओम सूर्याय नमः, ओम शनये नमः, ओम केतवे नमः, ओम ग्रहाय नमः, ओम ग्रहपतये नमः, ओम वराय नमः, ओम अत्रये नमः, ओम अत्रया नमस्कर्त्रे नमः, ओम मृगाबाण पर्याणाय नमः, ओम अनघाय नमः, ओम महातपसे नमः, ओम घोर तपसे नमः, ओम अधिनाथाय नमः, ओम दिन साधकाय नमः, ओम संवत्सकराय नमः, ओम मंत्राय नमः, ओम प्रमाणाय नमः, ओम परमाय तपसे नमः, ओम योगिने नमः, ओम योज्याय नमः, ओम महाबीजाय नमः, ओम महारेतसे नमः, ओम महाबलाय नमः, ओम सुवर्णरेतसे नमः, ओम सर्वज्ञाय नमः, ओम सुबीजाय नमः, ओम बीजवाहनाय नमः, ओम दशबाहवे नमः, ओम अनिमिषाय नमः, ओम नीलकंठाय नमः, ओम उमापतये नमः, ओम विश्वरूपाय नमः, ओम स्वयं श्रेष्ठाय नमः, ओम बलवीराय नमः, ओम अबलगण्याय नमः, ओम गणकर्त्रे नमः, ओम गणपते नमः, ओम दिग्वाससे नमः, ओम कामाय नमः, ओम मंत्रविद्ये नमः, ओम परम मंत्राय नमः, ओम सर्वभावकराय नमः, ओम हराय नमः, ओम कमंडलुधराय नमः, ओम धन्विने नमः, ओम बाणहस्ताय नमः, ओम कपालवत्ते नमः, ओम अश्निने नमः, ओम शतघिने नमः, ओम खडिगिने नमः, ओम पट्टिशने नमः, ओम आयुधिने नमः, ओम महते नमः, ओम स्त्रुवहस्ताय नमः, ॐ सुरूपाय नमः। ॐ तेजसे नमः। ॐ तेजस्करनिधये नमः। ॐ उष्णीषिणे नमः। ॐ सुक्वात्राय नमः। ॐ उद्ग्राय नमः। ॐ विनीताय नमः। ॐ दीर्घाय नमः। ॐ हरिकेशाय नमः। ॐ सुतीर्थाय नमः। ॐ कृष्णाय नमः। ॐ शृगालरूपाय नमः। ॐ सिद्धार्थाय नमः। ॐ मुण्डाय नमः। ॐ सर्वशुभङ्कराय नमः। ॐ अजाय नमः। ॐ बहुरूपाय नमः। ॐ गन्धधारिणे नमः। ॐ कपर्दिने नमः। ॐ ऊर्ध्वरेतसे नमः। ॐ ऊर्ध्वलिङ्गाय नमः। ॐ ऊर्ध्वशायिने नमः। ॐ नभस्थलाय नमः। ॐ त्रिजिटेने नमः। ॐ चिरवाससे नमः। ॐ रुद्राय नमः। ॐ सेनापतये नमः। ॐ विभवे नमः। ॐ अहश्वराय नमः। ॐ नक्तचराय नमः। ॐ तिग्ममन्यवे नमः। ॐ सुवर्चसाय नमः। ॐ गजघने नमः। ॐ दैत्यघने नमः। ॐ कालाय नमः। ॐ लोकधात्रे नमः। ॐ गुणाकराय नमः। ॐ सिंह शार्दूलरूपाय नमः। ॐ अर्धचारम्बरवृताय नमः। ॐ कालयोगिने नमः। ॐ महानादाय नमः। ॐ सर्वकमाय नमः। ॐ चतुष्थाप्मे नमः। ॐ निशाचरचराय नमः। ॐ प्रेतचारिणे नमः। ॐ भूतचारिणे नमः। ॐ महेश्वराय नमः। ॐ बहुभूताय नमः। ॐ बहुधराय नमः। ॐ सर्वभान्वे नमः। ॐ अमिताय नमः। ॐ गते नमः। ॐ नृत्यप्रियाय नमः। ॐ नृत्यनर्तनाय नमः। ॐ नर्तकाय नमः। ॐ सर्वलालसाय नमः। ॐ घोराय नमः। ॐ महातपसे नमः। ॐ महापाशाय नमः। ॐ नित्याय नमः। ॐ गिरिगृहाय नमः। ॐ नप्से नमः। ॐ सहस्रहस्ताय नमः। ॐ विजयाय नमः। ॐ व्यवसाय नमः। ॐ अतीन्द्रियाय नमः। ॐ अघर्षणाय नमः। ॐ धर्षणात्मने नमः। ॐ यज्ञघने नमः। ॐ कामनाशकाय नमः। ॐ दक्षयागपहरिणे नमः। ॐ शुष्हाय नमः। ॐ मध्यमाय नमः। ॐ तेजो अश्पहारिणे नमः। ॐ बलघने नमः। ॐ मुदिताय नमः। ॐ अर्थाय नमः। ॐ अजिताय नमः। ॐ अवराय नमः। ॐ गम्भीरघोषाय नमः। ॐ गम्भीराय नमः। ॐ गम्भीरबालवाहनाय नमः। ॐ नयोग्रोधरूपाय नमः। ॐ नयोग्रोधाय नमः। ॐ वृक्षकर्णस्थितये नमः। ॐ विभवे नमः। ॐ सुतीक्ष्णदशनाय नमः। ॐ महाकालाय नमः। ॐ महाननाय नमः। ॐ विश्वक्षेनाय नमः। ॐ हरये नमः। ॐ यज्ञाय नमः। ॐ संयोगपीठवाहनाय नमः। ॐ तीक्ष्णतापाय नमः। ॐ हर्यश्वाय नमः। ॐ सहायाय नमः। ॐ कर्मकालविद्ये नमः। ॐ विष्णुप्रसादिताय नमः। ॐ यज्ञाय नमः। ॐ समुद्राय नमः। ॐ वडवामुखाय नमः। ॐ हुताशन सहाय नमः। ॐ प्रशान्तत्मने नमः। ॐ हुताशनाय नमः। ॐ उग्रतेजसे नमः। ॐ महातेजसे नमः। ॐ जन्याय नमः। ॐ विजयकालविदे नमः। ॐ ज्योतिषाय नमः नमः। ॐ सिद्धये नमः। ॐ सर्वविग्रहाय नमः। ॐ शिखिने नमः। ॐ मुण्डिने नमः। ॐ जटिने नमः। ॐ ज्वलिने नमः। ॐ मूर्तिजाय नमः। ॐ मूर्धगाय नमः। ॐ बलिने नमः। ॐ वेणवीने नमः। ॐ पण्विने नमः। ॐ तालिने नमः। ॐ खलिने नमः। ॐ कालकण्टकणाय नमः। ॐ नक्षत्रविग्रहतमये नमः। ॐ गुणबुद्धये नमः। ॐ ल्याय नमः। ॐ अगमाय नमः। ॐ प्रजापतये नमः। ॐ विश्वबाहवे नमः। ॐ विभागाय नमः। ॐ सर्वगाय नमः। ॐ अमुखाय नमः। ॐ विमोचनाय नमः। ॐ सुश्रणाय नमः। ॐ हिरण्यकवचोद्वाय नमः। ॐ मेढ्रजाय नमः। ॐ बलचारिणे नमः। ॐ महीचारिणे नमः। ॐ स्तृताय नमः। ॐ सर्वतुर्यनिनदेने नमः। ॐ सर्वतोद्युपरिग्रहाय नमः। ॐ व्यालरूपाय नमः। ॐ गुहवासिने नमः। ॐ गुहाय नमः। ॐ मालिने नमः। ॐ तरङ्गविद्ये नमः। ॐ त्रिदशाय नमः। ॐ त्रिकालधृशे नमः। ॐ कर्मसर्वबन्धिविमोचनाय नमः। ॐ असुरेन्द्राणां बन्धनाय नमः। ॐ युधि शत्रुविनाशनाय नमः। ॐ साङ्ख्यप्रसदाय नमः। ॐ दुर्वाससे नमः। ॐ सर्वसाधुनिषेविताय नमः। ॐ प्रस्कन्दनाय नमः। ॐ प्रस्कन्दाय नमः। ॐ विभाग्याय नमः। ॐ अतुलाय नमः। ॐ यज्ञविभागविदे नमः। ॐ सर्ववासाय नमः। ॐ सर्वचारिणे नमः। ॐ दुर्वाससे नमः। ॐ वासवाय नमः। ॐ अमराय नमः। ॐ हेमाय नमः। ॐ हेमकराय नमः। ॐ अयज्ञाय नमः। ॐ सर्वधारिणे नमः। ॐ धरोत्तमाय नमः। ॐ लोहिताक्षाय नमः। ॐ महाक्षाय नमः। ॐ विजयाक्षाय नमः। ॐ विशारदाय नमः। ॐ सङ्ग्रहाय नमः। ॐ निग्रहाय नमः। ॐ कर्त्रे नमः। ॐ सर्वचिरनिवासनाय नमः। ॐ मुख्याय नमः। ॐ अमुख्याय नमः। ॐ देहाय नमः। ॐ काहल्ये नमः। ॐ सर्वकामदाय नमः। ॐ सर्वकालप्रसादाय नमः। ॐ सुबलाय नमः। ॐ बलरूपधृशे नमः। ॐ सर्वकामवराय नमः। ॐ सर्वदाय नमः। ॐ सर्वतोमुखाय नमः। ॐ आकाशनिर्रूपाय नमः। ॐ निपातिने नमः। ॐ अवशाय नमः। ॐ खगाय नमः। ॐ रौद्ररूपाय नमः। ॐ अंशवे नमः। ॐ आदित्याय नमः। ॐ बहुरश्मये नमः। ॐ सुवर्चसीने नमः। ॐ वासुवेगाय नमः। ॐ महावेगाय नमः। ॐ मनोवेगाय नमः। ॐ निशाचराय नमः। ॐ सर्ववासिने नमः। ॐ श्रियावासिने नमः। ॐ उपदेशकराय नमः। ॐ अकराय नमः। ॐ मुनये नमः। ॐ आत्मनिरोलकाय नमः। ॐ संभग्नाय नमः। ॐ सहस्रदाय नमः। ॐ पक्षिणे नमः। ॐ पक्षरूपाय नमः। ॐ अतिदीप्ताय नमः। ॐ विषाम्पतये नमः। ॐ उन्मादाय नमः। ॐ मदनाय नमः। ॐ कामाय नमः। ॐ अश्वत्थाय नमः। ॐ अर्धकराय नमः। ॐ यशसे नमः। ॐ वामदेवाय नमः। ॐ वामाय नमः। ॐ प्राचे नमः। ॐ दक्षिणाय नमः। ॐ वामनाय नमः। ॐ सिद्धयोगिने नमः। ॐ महर्षये नमः। ॐ सिद्धार्थाय नमः। ॐ सिद्धसाधकाय नमः। ॐ भिक्षवे नमः। ॐ भिक्षरूपाय नमः। ॐ विपणाय नमः। ॐ मर्दवे नमः। ॐ अव्याय नमः। ॐ महासेनाय नमः। ॐ विशाखाय नमः। ॐ षष्टिभागाय नमः। ॐ गवाम्पतये नमः। ॐ वज्रहस्ताय नमः। ॐ विष्कम्भिने नमः। ॐ चमुर्स्तनभाय नमः। ॐ वृतावृत्कराय नमः। ॐ तालाय नमः। ॐ मध्वे नमः। ॐ मधुकलोचनाय नमः। ॐ वाचस्पत्याय नमः। ॐ वाजस्नाय नमः। ॐ नित्यं श्रमपूजिताय नमः। ॐ ब्रह्मचारिणे नमः। ॐ लोकचारिणे नमः। ॐ सर्वचारिणे नमः। ॐ विचारविद्ये नमः। ॐ ईशानाय नमः। ॐ ईश्वराय नमः। ॐ कालाय नमः। ॐ निशाचारिणे नमः। ॐ पिनाकवत्ते नमः। ॐ निमित्तस्थाय नमः। ॐ निमित्ताय नमः। ॐ नन्दये नमः। ॐ नन्दीकराय नमः। ॐ हर्ष्ये नमः। ॐ नन्दीश्वराय नमः। ॐ नन्दिने नमः। ॐ नन्दनाय नमः। ॐ नन्दिवर्धनाय नमः। ॐ भागहारिणे नमः। ॐ निहन्त्रे नमः। ॐ कालाय नमः। ॐ ब्रह्मणे नमः। ॐ पितामहाय नमः। ॐ चतुर्मुखाय नमः। ॐ महालिङ्गाय नमः। ॐ चारुलिङ्गाय नमः। ॐ लिङ्गाध्यक्षाय नमः। ॐ सुराध्यक्षाय नमः। ॐ योगाध्यक्षाय नमः। ॐ योगावहाय नमः। ॐ बीजाध्यक्षाय नमः। ॐ बीजकर्त्रे नमः। ॐ अध्यात्मानुगताय नमः। ॐ बलाय नमः। ॐ इतिहासाय नमः। ॐ सकल्पाय नमः। ॐ गौतमाय नमः। ॐ निशाकराय नमः। ॐ दम्भाय नमः। ॐ अदम्भाय नमः। ॐ वेदम्भाय नमः। ॐ वश्याय नमः। ॐ वशकराय नमः। ॐ कलये नमः। ॐ लोककर्त्रे नमः। ॐ पशुपतये नमः। ॐ महाकर्त्रे नमः। ॐ अनौषधाय नमः। ॐ अक्षराय नमः। ॐ परमाय ब्रह्मणे नमः। ॐ बलवते नमः। ॐ शक्राय नमः। ॐ नितये नमः। ॐ अनितये नमः। ॐ शुद्धात्मने नमः। ॐ शुद्धाय नमः। ॐ मान्याय नमः। ॐ गतागताय नमः। ॐ बहुप्रसादाय नमः। ॐ सुस्वप्राय नमः। ॐ दर्पणाय नमः। ॐ अमित्रिजिते नमः। ॐ वेदकाराय नमः। ॐ मन्त्रकाराय नमः। ॐ विदुषे नमः। ॐ समरमर्दनाय नमः। ॐ महामेघनिवासिने नमः। ॐ महाघोराय नमः। ॐ वशिने नमः। ॐ कराय नमः। ॐ अग्निज्वालाय नमः। ॐ महाज्वलाय नमः। ॐ अतिद्रुमाय नमः। ॐ हुताय नमः। ॐ हविषे नमः। ॐ वृषणाय नमः। ॐ शङ्कराय नमः। ॐ नित्यं वर्चस्विने नमः। ॐ धूमकेतुनाय नमः। ॐ नीलाय नमः। ॐ अङ्गलुब्धाय नमः। ॐ शोभनाय नमः। ॐ निर्वग्रहाय नमः। ॐ स्वस्तिदाय नमः। ॐ स्वस्तिभावाय नमः। ॐ भागिने नमः। ॐ भागकराय नमः। ॐ लघ्वे नमः। ॐ उत्सुकाय नमः। ॐ महागाय नमः। ॐ महागर्भपराणाय नमः। ॐ कृष्णवर्णाय नमः। ॐ सुवर्णाय नमः। ॐ सर्वदेहिनामिन्द्रियाय नमः। ॐ महापादाय नमः। ॐ महाहस्ताय नमः। ॐ महाकायाय नमः। ॐ महायशेष नमः। ॐ महाघुर्ग्ने नमः। ॐ महामात्राय नमः। ॐ महानेत्राय नमः। ॐ निशाल्याय नमः। ॐ महान्तकाय नमः। ॐ महाकर्णाय नमः। ॐ महुष्ठाय नमः। ॐ महाहन्वे नमः। ॐ महानाशाय नमः। ॐ महाकम्वते नमः। ॐ महाग्रीवाय नमः। ॐ शमशानभाजे नमः। ॐ महावक्षसे नमः। ॐ महोर्स्काय नमः। ॐ अन्तरात्मने नमः। ॐ मृगालयाय नमः। ॐ लम्बनाय नमः। ॐ लम्बितोष्ठनां नमः। ॐ महामायाय नमः। ॐ पयोनिधये नमः। ॐ महादन्ताय नमः। ॐ महाद्रष्टाय नमः। ॐ महाजिह्वाय नमः। ॐ महामुखाय नमः। ॐ महानखाय नमः। ॐ महारोमणे नमः। ॐ महाकोशाय नमः। ॐ महाजटाय नमः। ॐ प्रसन्नाय नमः। ॐ प्रसादाय नमः। ॐ प्रत्याय नमः। ॐ गिरिसाधनाय नमः। ॐ स्नेहाय नमः। ॐ अस्नेहाय नमः। ॐ अजिताय नमः। ॐ महामुनये नमः। ॐ वृक्षकाराय नमः। ॐ वृक्षकेतवे नमः। ॐ अनलाय नमः। ॐ गण्डलिने नमः। ॐ मेरुधाम्ने नमः। ॐ देवाधिपतये नमः। ॐ अर्धवर्षीषाय नमः। ॐ सामास्याय नमः। ॐ वृक्षसहस्रमेतिक्षणाय नमः। ॐ यजुपादभुजाय नमः। ॐ गुह्याय नमः। ॐ प्रकाशाय नमः। ॐ जगमाय नमः। ॐ अमोघार्थाय नमः। ॐ प्रसादाय नमः। ॐ अभिगम्याय नमः। ॐ सुदर्शनाय नमः। ॐ उपकाराय नमः। ॐ प्रियाय नमः। ॐ सर्वस्मै नमः। ॐ कनकाय नमः। ॐ काञ्चनछवये नमः। ॐ नाभये नमः। ॐ नन्दिकराय नमः। ॐ भवाय नमः। ॐ पुष्करस्थपतये नमः। ॐ स्थिराय नमः। ॐ द्वादशाय नमः। ॐ त्रासनाय नमः। ॐ आद्याय नमः। ॐ यज्ञाय नमः। ॐ यज्ञसमाहिताय नमः। ॐ नक्ताय नमः। ॐ कलये नमः। ॐ कालाय नमः। ॐ मकराय नमः। ॐ कालपूजिताय नमः। ॐ सगणाय नमः। ॐ गणकाराय नमः। ॐ भूतवाहनसार्थये नमः। ॐ भस्मशयाय नमः। ॐ भस्मगोप्त्रे नमः। ॐ भस्मभूताय नमः। ॐ तर्वे नमः। ॐ गणाय नमः। ॐ लोकपालाय नमः। ॐ अलोकाय नमः। ॐ महात्मने नमः। ॐ सर्वपूजिताय नमः। ॐ शुक्लाय नमः। ॐ त्रिशुक्लाय नमः। ॐ सम्पन्नाय नमः। ॐ शुचये नमः। ॐ भूतनेशि निविताय नमः। ॐ आश्रमस्थाय नमः। ॐ क्रियावस्थाय नमः। ॐ विश्वकर्मतये नमः। ॐ वराय नमः। ॐ विशालशाखाय नमः। ॐ ताम्रोष्ठाय नमः। ॐ अम्बुजालाय नमः। ॐ सुनिश्चलाय नमः। ॐ कपिलाय नमः। ॐ कपिशाय नमः। ॐ शुक्लाय नमः। ॐ आयुषे नमः। ॐ परस्मै नमः। ॐ अपरस्मै नमः। ॐ गन्धर्वाय नमः। ॐ अदितये नमः। ॐ ताक्षयाय नमः। ॐ सुवेग्याय नमः। ॐ सुशारदाय नमः। ॐ परश्वधायुधाय नमः। ॐ देवाय नमः। ॐ अनुकारिणे नमः। ॐ सुबान्धध्वाय नमः। ॐ तुम्बवीणाय नमः। ॐ महाक्रोधाय नमः। ॐ ऊर्ध्वरेतसे नमः। ॐ जलेशयाय नमः। ॐ उग्राय नमः। ॐ वंशकराय नमः। ॐ वंशाय नमः। ॐ वंशनादाय नमः। ॐ अनिनिन्दिताय नमः। ॐ सर्वाङ्गरूपाय नमः। ॐ मायाविने नमः। ॐ सुहृदे नमः। ॐ अनिलाय नमः। ॐ अनलाय नमः। ॐ बन्धनाय नमः। ॐ बन्धकर्त्रे नमः। ॐ सुबन्धनविमोचनाय नमः। ॐ सयज्ञारये नमः। ॐ सकामाराय नमः। ॐ महादृष्टाय नमः। ॐ महायुद्धाय नमः। ॐ बहुधा निन्दताय नमः। ॐ सर्वाय नमः। ॐ शङ्कराय नमः। ॐ शङ्कराय नमः। ॐ अर्धनाय नमः। ॐ अमरशरेशाय नमः। ॐ महादेवाय नमः। ॐ विश्वदेवाय नमः। ॐ सुरारिद्धिने नमः। ॐ अहिबुर्धनाय नमः। ॐ अनिलाभाय नमः। ॐ चेकितायनाय नमः। ॐ हविषे नमः। ॐ अजैकपदे नमः। ॐ कापालिने नमः। ॐ त्रिशङ्कवे नमः। ॐ अजिताय नमः। ॐ शिवाय नमः। ॐ धन्वन्तरे नमः। ॐ धूमकेतवे नमः। ॐ स्कन्दाय नमः। ॐ वैश्रवणाय नमः। ॐ धात्रे नमः। ॐ शक्राय नमः। ॐ विष्णवे नमः। ॐ मित्राय नमः। ॐ त्वष्ट्रे नमः। ॐ ध्रुवाय नमः। ॐ धराय नमः। ॐ प्रभावाय नमः। ॐ सर्वगाय वैवे नमः। ॐ अरण्यम्ये नमः। ॐ सवित्रे नमः। ॐ रवये नमः। ॐ उषङ्गवे नमः। ॐ विधात्रे नमः। ॐ मान्धत्रे नमः। ॐ भूतभावनाय नमः। ॐ विभवे नमः। ॐ वर्णविभाविने नमः। ॐ सर्वकामगुणवाहाय नमः। ॐ पद्मनाभाय नमः। ॐ महागर्भाय नमः। ॐ चन्द्रवक्त्राय नमः। ॐ अनिलाय नमः। ॐ अनलाय नमः। ॐ बलवते नमः। ॐ उपशान्ताय नमः। ॐ पुराणाय नमः। ॐ पुण्यज्जूरिणे नमः। ॐ कुरुकर्त्रे नमः। ॐ कुरुवासिने नमः। ॐ कुरुभूताय नमः। ॐ गुणौषधाय नमः। ॐ सर्वाशयाय नमः। ॐ दर्भचारिणे नमः। ॐ सर्वेषां प्राणिनां पतये नमः। ॐ देवदेवाय नमः। ॐ सुभासक्ताय नमः। ॐ सते नमः। ॐ असते नमः। ॐ सर्वरत्नविदे नमः। ॐ कैलाशगिरिवासिने नमः। ॐ ह्रीं विद्धि संश्राय नमः। ॐ कुलहारिणे नमः। ॐ कुलकर्त्रे नमः। ॐ बहुविधाय नमः। ॐ बहुप्रदाय नमः। ॐ वणिजाय नमः। ॐ वर्धकीने नमः। ॐ वृक्षाय नमः। ॐ बकुलाय नमः। ॐ चन्दनाय नमः। ॐ छदाय नमः। ॐ सारग्रीवाय नमः। ॐ महाजत्रवे नमः। ॐ अलोलाय नमः। ॐ महोषधाय नमः। ॐ सिद्धार्थकारिणे नमः। ॐ सिद्धार्थाय नमः। ॐ छन्दोव्याकरणोत्तराय नमः। ॐ सिंहनादाय नमः। ॐ सिंहद्रष्टाय नमः। ॐ सिंहगाय नमः। ॐ सिंहवाहनाय नमः। ॐ प्रभावत्मने नमः। ॐ जगत्कालस्थलाय नमः। ॐ लोकहिताय नमः। ॐ तर्वे नमः। ॐ सारङ्गाय नमः। ॐ नवचक्रगाय नमः। ॐ केतुमालिने नमः। ॐ सभावनाय नमः। ॐ भूतालयाय नमः। ॐ भूतपतये नमः। ॐ अहोरात्राय नमः। ॐ अनिन्दताय नमः। ॐ सर्वभूतानां वहित्रे नमः। ॐ सर्वभूतानां निलयाय नमः। ॐ विभवे नमः। ॐ वभाय नमः। ॐ अमोघाय नमः। ॐ शयताय नमः। ॐ अश्वाय नमः। ॐ भोजनाय नमः। ॐ प्राणधारणाय नमः। ॐ धृतिमते नमः। ॐ मतिमते नमः। ॐ दक्षाय नमः। ॐ सत्कृताय नमः। ॐ युगाधिपयाय नमः। ॐ गोपालाय नमः। ॐ गोप्ताय नमः। ॐ ग्रामाय नमः। ॐ गोचमरवसनाय नमः। ॐ हराय नमः। ॐ हिरण्यबाहवे नमः। ॐ प्रवेशिनां गुहापालाय नमः। ॐ प्रकृष्टराय नमः। ॐ महाहर्षाय नमः। ॐ जितकामाय नमः। ॐ जितेन्द्रियाय नमः। ॐ गान्धाराय नमः। ॐ सुवासाय नमः। ॐ तपःशक्ताय नमः। ॐ रतये नमः। ॐ नराय नमः। ॐ महागीताय नमः। ॐ महानृत्याय नमः। ॐ अप्सरगणसेविताय नमः। ॐ महाकेतवे नमः। ॐ महाधात्वे नमः। ॐ नेकसानुचराय नमः। ॐ चलाय नमः। ॐ आवेदिन्याय नमः। ॐ आदेशाय नमः। ॐ सर्वगन्धसुखवाहाय नमः। ॐ तोरणाय नमः। ॐ तारणाय नमः। ॐ वाताय नमः। ॐ परिध्यै नमः। ॐ पतिखेचराय नमः। ॐ संयोगवर्धनाय नमः। ॐ वृद्धाय नमः। ॐ अतिवृद्धाय नमः। ॐ गुणाधिकाय नमः। ॐ नित्याय आत्मसहायाय नमः। ॐ देवासुरपतये नमः। ॐ पत्ये नमः। ॐ युक्ताय नमः। ॐ युक्तबाहवे नमः। ॐ देवाय दिवसुपर्णाय नमः। ॐ आषाढाय नमः। ॐ सुषाढाय नमः। ॐ ध्रुवाय नमः। ॐ हरिणाय नमः। ॐ हराय नमः। ॐ आवार्तमानेभ्यो वपुषे नमः। ॐ वसुश्रेष्ठाय नमः। ॐ महापथाय नमः। ॐ विंशाशिरोहारिणे नमः। ॐ सर्वलक्षणलक्षिताय नमः। ॐ अक्षाय रथयोगिने नमः। ॐ सर्वयोगिने नमः। ॐ महाबलाय नमः। ॐ समाम्नाय नमः। ॐ समाम्नाय नमः। ॐ तीर्थदेवाय नमः। ॐ महारथाय नमः। ॐ निर्जीवाय नमः। ॐ जीवनाय नमः। ॐ मन्त्राय नमः। ॐ सुभाक्षाय नमः। ॐ बहुकर्कशाय नमः। ॐ रत्नप्रभूताय नमः। ॐ रत्नागाय नमः। ॐ महान् वनिपानविदे नमः। ॐ मूलाय नमः। ॐ विलासाय नमः। ॐ अमृताय नमः। ॐ व्यक्ताय नमः। ॐ तपोनिधिये नमः। ॐ आरोहणाय नमः। ॐ अधिरोहाय नमः। ॐ शीलधारिणे नमः। ॐ महायशसे नमः। ॐ सेनाकल्पाय नमः। ॐ महाकल्पाय नमः। ॐ योगाय नमः। ॐ युगकराय नमः। ॐ हरये नमः। ॐ युगरूपाय नमः। ॐ महारूपाय नमः। ॐ महानागहनाय नमः। ॐ अवधाय नमः। ॐ न्यायनिर्वणाय नमः। ॐ पादाय नमः। ॐ पण्डिताय नमः। ॐ अचलोपमाय नमः। ॐ बहुमालाय नमः। ॐ महामलाय नमः। ॐ शश्विनहरसुलोचनाय नमः। ॐ विस्ताराय लवण्याकूपाय नमः। ॐ त्रियुगाय नमः। ॐ सफलोदाय नमः। ॐ त्रिलोचनाय नमः। ॐ विष्णुगाय नमः। ॐ वणिविद्धाय नमः। ॐ जटाधराय नमः। ॐ विन्द्ववे नमः। ॐ विसर्गाय नमः। ॐ सुमुखाय नमः। ॐ शराय नमः। ॐ सर्वायुधाय नमः। ॐ सहाय नमः। ॐ निवेदनाय नमः। ॐ सुखाजाताय नमः। ॐ सुगन्धाराय नमः। ॐ महाधनुषे नमः। ॐ भगवते गन्धपालिने नमः। ॐ सर्वकर्मणमुत्थनाय नमः। ॐ मन्थनाय बहुलाय वायवे नमः। ॐ सकलाय नमः। ॐ सर्वलोचनाय नमः। ॐ तलस्थलाय नमः। ॐ करस्थलिने नमः। ॐ ऊर्ध्वसहनाय नमः। ॐ महते नमः। ॐ छत्राय नमः। ॐ सुच्छत्राय नमः। ॐ विख्यातलोकाय नमः। ॐ सर्वाश्रयकर्माय नमः। ॐ मुण्डाय नमः। ॐ विरूपाय नमः। ॐ विकृताय नमः। ॐ दण्डिने नमः। ॐ कुण्डिने नमः। ॐ विकुर्वणाय नमः। ॐ हरक्षाय नमः। ॐ कुकुभाय नमः। ॐ वर्जिणे नमः। ॐ शतजिह्वाय नमः। ॐ सहस्रपादे सहस्रमूर्धने नमः। ॐ देवेन्द्राय नमः। ॐ सर्वदेवमयाय नमः। ॐ गुरवे नमः। ॐ सहस्रबाहवे नमः। ॐ सर्वङ्गाय नमः। ॐ शरणाय नमः। ॐ सर्वलोककृते नमः। ॐ पवित्राय नमः। ॐ त्रिकुङ्कमन्त्राय नमः। ॐ कनिष्ठाय नमः। ॐ कृष्णपिङ्गलाय नमः। ॐ ब्रह्मदण्डविनिर्मन्त्रे नमः। ॐ शतघ्नी पापशक्तिमते नमः। ॐ पद्मगर्भाय नमः। ॐ महागर्भाय नमः। ॐ ब्रह्मगर्भाय नमः। ॐ जलोद्ध्वाय नमः। ॐ गभस्तये नमः। ॐ ब्रह्मकृते नमः। ॐ ब्रह्मिणे नमः। ॐ ब्रह्मविद्ये नमः। ॐ ब्रह्मण्याय नमः। ॐ गतये नमः। ॐ अनन्तकृपाय नमः। ॐ नेकात्मने नमः। ॐ अनन्तरूपाय नमः। ॐ स्वयंभुवाय तिङ् तेजसे नमः। ॐ ऊर्ध्वगात्मने नमः। ॐ पशुपतये नमः। ॐ वान्तरहसे नमः। ॐ मनोज्वाय नमः। ॐ चन्दनिने नमः। ॐ पद्मनालाग्राय नमः। ॐ सुरभ्युत्तरणाय नमः। ॐ नराय नमः। ॐ कर्णिकारमहास्त्रिगुणे नमः। ॐ नीलमूलये नमः। ॐ पिनाकधृते नमः। ॐ उमापतये नमः। ॐ उमाकान्ताय नमः। ॐ जाह्नवीधृते नमः। ॐ उमाधवाय नमः। ॐ वराहाय नमः। ॐ वरदाय नमः। ॐ वरेण्याय नमः। ॐ सुमाहस्वनाय नमः। ॐ महाप्रसादाय नमः। ॐ दमनाय नमः। ॐ शत्रुघ्ने नमः। ॐ श्वेतपिङ्गलाय नमः। ॐ पितात्मने नमः। ॐ परमात्मने नमः। ॐ प्रयतात्मने नमः। ॐ प्रधानधृते नमः। ॐ सर्वपार्श्वमुखाय नमः। ॐ त्रयक्षाय नमः। ॐ धर्मसाधारणावराय नमः। ॐ धर्मसाधारणाय वराय नमः। ॐ चराचरात्मने नमः। ॐ सूक्ष्मतात्मने नमः। ॐ अमृताय ग्रीवशवैराय नमः। ॐ साध्याशये नमः। ॐ आदित्याय वसवे नमः। ॐ विवस्वते सवितामृताय नमः। ॐ व्यासाय नमः। ॐ संक्षेपाय विस्तराय सकराय नमः। ॐ प्रयाय नमः। ॐ ऋत्वे नमः। ॐ संवत्सराय नमः। ॐ मासाय नमः। ॐ पक्षाय नमः। ॐ सङ्ख्यासमापनाय नमः। ॐ कलाभ्यो नमः। ॐ काष्ठाभ्यो नमः। ॐ लवेभ्यो नमः। ॐ मात्राभ्यो नमः। ॐ मुहूर्ताहक्ष्पाभ्यो नमः। ॐ क्षणेभ्यो नमः। ॐ विश्वक्षेत्राय नमः। ॐ प्राजीबीजाय नमः। ॐ लिङ्गाय नमः। ॐ आद्याय नमः। ॐ सते नमः। ॐ असते नमः। ॐ व्यक्ताय नमः। ॐ अव्यक्ताय नमः। ॐ पित्रे नमः। ॐ मात्रे नमः। ॐ पितामहाय नमः। ॐ स्वर्गद्वाराय नमः। ॐ प्रजाद्वाराय नमः। ॐ मोक्षद्वाराय नमः। ॐ त्रिविष्टापाय नमः। ॐ निर्वाणाय नमः। ॐ हृद्नाय नमः। ॐ ब्रह्मलोकाय नमः। ॐ परस्य गतये नमः। ॐ देवासुरविनिर्मात्रे नमः। ॐ देवासुरपराणाय नमः। ॐ देवासुरगुरवे नमः। ॐ देवाय नमः। ॐ देवासुरनमस्कृताय नमः। ॐ देवासुरमहामात्राय नमः। ॐ देवासुरगणाश्रयाय नमः। ॐ देवासुरगणाध्यक्षाय नमः। ॐ देवासुरगणागणत्रे नमः। ॐ देवातिदेवाय नमः। ॐ देवर्षे नमः। ॐ देवासुरवरप्रदाय नमः। ॐ देवासुरेश्वराय नमः। ॐ विस्मय नमः। ॐ देवासुरमहेश्वराय नमः। ॐ सर्वदेवमयाय नमः। ॐ अचिन्त्याय नमः। ॐ देवात्मने नमः। ॐ आत्मसंभवाय नमः। ॐ उद्दिदे नमः। ॐ त्रिविक्रमाय नमः। ॐ वेद्याय नमः। ॐ विरत्से नमः। ॐ निरत्से नमः। ॐ अमराय नमः। ॐ इड्याय नमः। ॐ हस्तेश्वराय नमः। ॐ व्याघ्राय नमः। ॐ देवसिंहाय नमः। ॐ नरशभाय नमः। ॐ विबुधाय नमः। ॐ अग्रवराय नमः। ॐ सूक्ष्माय नमः। ॐ सर्वदेवाय नमः। ॐ तपोमयाय नमः। ॐ सुयुक्ताय नमः। ॐ शोभनाय नमः। ॐ वज्रिणे नमः। ॐ प्रासानां प्रभाय नमः। ॐ अव्याय नमः। ॐ गुहाय नमः। ॐ कान्ताय नमः। ॐ निर्जाय सर्गाय नमः। ॐ पवित्राय नमः। ॐ सर्वपावनाय नमः। ॐ शृङ्गिणे नमः। ॐ श्रृङ्गप्रियाय नमः। ॐ बभ्रवे नमः। ॐ राम राजाय नमः। ॐ राजराजाय नमः। ॐ निरामाय नमः। ॐ अभिरामाय नमः। ॐ सुरगण्याय नमः। ॐ विरामाय नमः। ॐ सर्वसाधनाय नमः। ॐ ललाटाक्षाय नमः। ॐ विश्वदेवाय नमः। ॐ हरिणाय नमः। ॐ ब्रह्मवर्चसे नमः। ॐ स्थावरणां पतये नमः। ॐ नियमेन्द्रिवर्धनाय नमः। ॐ सिद्धार्थाय नमः। ॐ सिद्धभूतार्थाय नमः। ॐ अचिन्त्याय नमः। ॐ सत्यव्रताय नमः। ॐ शुचये नमः। ॐ व्रतादीपाय नमः। ॐ परस्मै नमः। ॐ ब्रह्मणे नमः। ॐ भक्तानां परमाय गते नमः। ॐ विमुक्ताय नमः। ॐ मुक्ततेजसे नमः। ॐ श्रीमते नमः। ॐ श्रीवर्धनाय नमः। ॐ जगते नमः। इति श्रीमहाभारते अनुशासन पर्वणि श्री शिव सहस्त्रनामावली संपूर्णम। जो आपको ये वीडियो अच्छी लगी हो तो please like share and subscribe करें और कमेंट बॉक्स में हर हर महादेव लिखें। देखने के लिए धन्यवाद। जय हिंद, जय भारत।